हरिः ओम्। श्रीमद्भागवत महापुराणं प्रथमः स्कन्धः नवमोऽध्यायः। सुत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवत्सया ततो विनशनं प्रागात् यत्र देवव्रतोपतत् तथा ते भ्रातरः सर्वे सदस्वै स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासद्योम्यादयस्तथा भगवानपि विप्रर्षे रथेन सधनञ्जयः सतैर्व्यारोचतः नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरम् प्रणेमु पाण्डवा भीष्मं सानुगासः चक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम् पर्वतो नारदो धम्यो भगवान् बादरायणः बृहदस्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्र प्रमदस्त्रितो कृत्समदोसितः कक्षीवान् गौतमो त्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मला शिष्योरूपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरम् रिद्धिस्थं पूजयामास मायायोत्पातविग्रहम् पाण्डुपुत्रानुपासेनां पश्रय प्रेमसङ्गताम् अव्याचष्टानुरागास्त्री रन्धीभूतेन चक्षुषा अहो कृष्णमहोदन्यं विद्युतं धर्मनन्दनां जीवितुं नार्हतः क्लिष्टं विप्रधर्माच्युताश्रयाः स्थिते ते रथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ततोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियां सपालो यद्वशे लोको वायोरीव घनावलिः यत्र धर्मसुतो राजा गदापाणिर्विर्कोदरः विष्णुस्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न यस्य कर्हिचिद् राजन् पुमान् वेद विदित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रं व्यवस्य वरतर्षभः तस्यानुवहितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षात् अद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति विष्णुषु अस्यानुभावं भगवान् वेदं गुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सच्चितं दूतं सौहृदादथ सारथिम् सर्वात्मनः समदृष्टो हृद्वयस्यानहङ्कृते तत्कृतं मतिवैष्णम्यं निरवध्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मेषुस्त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यत्रामकरकीर्तयम् त्यजेत् कलेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनम्यहं प्रसन्नः सारुणलोचनोल्लसन् मुखाम्बुजो ध्यानपतश्चतुर्भुजः सुत उवाच युधिष्ठिरस्तदा कर्ण शयानं सरपञ्जरे अपृच्छद् द्विविधान् धर्मान् नृषीणां चानुशृण्वतां पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपादिभ्यः माम्नातो भयलक्षणां दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागसः स्त्रीधर्मान् भगवान् धर्मान् समासभ्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुनेः नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य सकाला प्रत्युपस्थितः यो योगिनश्छन्दमृत्युर्वाञ्छितस्सुतरायणः तदोपसंहृत्य गिरः सहस्रणीर्विमुक्तसङ्गमन आदिपौरुषे कृष्णलसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदुग्व्यधारयत्
विशुद्धया धारणया हताशुभास् तदीक्षयैर्वासगतायुधव्यतः निवृत्त सर्वेन्द्रियवृत्तिविभ्रमस् तुष्टावजन्यं विसृजन् जनार्दनम्। श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचित् विहर्तुं प्रकृतिमुपेयुषि यद्भवा प्रवाहा त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवद्या युदितुरगरजो विदुम्ब्रविश्वकुचललितश्रमवार्युलाङ्कृतास्ये मम निशितखेर्विभिद्यमाना त्वचि विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्वलयोरथं निवेश्य सुतवति परसैनिकायुधक्ष्ण्यां हरितवति पार्थसखेरतिर्ममास्तु व्यवहितप्रतिनाथमुखं निरीक्ष्य स्वजनवदाब्धिमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यश्चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा नृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाञ्चलद्गुर् हरिरिवहन्तुमिवं गतोत्तरीयः शितविशिखहतो शीर्णदंसा शतजपरिप्लुत आततायिनो मे प्रसवमभिससारमदवधायं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आत्ततोत्रे धृतः यरस्मनि तच्छ्रयं तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमुर्षो यमिह निरीक्ष्य हता गता स्वरूपं ललितगतिविलासवल्गुहास प्रणय निरीक्षण कल्पितोरुमानाः कृतमनुकृतवृत्त्य उन्मदान्धा प्रकृतिमगन् किल यस्य गोपबध्वः मुनिगण नृपवर्य संकुलेन्तः सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम दृशि गोचर एषा विरात्मा तमिममहमजं शरीरभाजं हृदि हृदि दृष्टिममात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्ति विधूतभेदमोहः। सुत उवाच कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः मन्यात्मानमावेश्य श्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयं शिवदिनात्यये तदुन्दुभयो नेदुर्देवमानववादिता सशंसु साधवो राज्ञं खात्पेतु पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परे तस्य भार्गवः युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टो गुरुमुनयो दृष्ट्वा कृष्णं तद् गुह्यनामभिः ततस्ते कृष्णहृदया सश्रमान् प्रयुयुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्य प्रलम्भो नाम नवमोत्सवः।